ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नो दिविः सीदसादनम् श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्रियवतु वाग्देव्यै नमः। अग्निमीले पुरोहितं यज्ञस्य देवमृत्युजम् होतारं रत्नधारमम् इषेद्वोषेद्वा वायवस्तदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। अग्नायाहि वीतये गृणानो हव्यदातये विहोता सत्सि परिषि शन्नो देवीरविष्टय आपो भवन्तु वीतये शयोरविश्रवन्तुः। ऋणश्वपाजप्रसिद्धिं पृथ्वीयागिराजे वामवागुन्दिवेन त्रिष्वीमनुप्रसिद्धिं द्रोणानोस्तासि विद्यरक्षसस्तविष्टैः तव भ्रमास आशुया पतन्त्यनुस्पृशदृशदाशोषुषाणः तवोगश्यग्ने जुह्वा पतङ्गान सन्दितो विसृज विश्वरुल्काः प्रदिस्पशो विसृजतोर्नितमो भवापायुर्विशो अस्या अदब्धा यो नो दूरे अघशपुंसो यो अन्त्यग्ने माकिष्टे व्यद्याददर्शीत् उदग्ने तिष्ठः प्रत्यादनुष्मन्यमित्रागुं पोषदादिमहेते यो नो अरादिगुं समिधानचक्रे नीचातं दक्षतसन्नशुष्कम् ऊर्ध्वो भव प्रतिविद्याद्यस्मदा विष्णुष्वदैव्यान्यग्ने अवस्थिरा तनुहियातु जूनां जामिमजामिं प्रमृणीहि शत्रून् सते जानाति सुमतीयविष्टयैवदे ब्रह्मणे गातुमैरत् विश्वान्यस्मै सुदिनानि रायोर्जुम्नान्यर्यो विदुरो अविद्योत् सेदग्ने अस्तु सुभगः सुदानुर्यस्त्वा नित्येन हविषाय उक्तैः विप्रीशति स्वायुषि दुरोणे विश्वे तस्मै सुदिना सा सदृष्टिः अर्चामि ते सुमतिन्द्रोश्रवास्रन्ते वावाता जरतामियन्यैः स्वश्वास्त्वा सुरतामर्जयेमास्मे शत्राणि धारयेरनुद्यून् इहत्वा भूर्याचरेतु पद्मं दोषावस्तद्दीतिवागुं समनुद्यून् क्रीडन्तस्त्वा सुमनसः सवेमा विद्युम्नातस्तिवागुंसो जनानाम् यस्त्वा स्वश्वश्रुहिरण्यो अग्नौ उपयाति वसुमतारतेन तस्य त्राता भवसि तस्य सखायस्त आदित्यमानुषव्युजोषत् महोरुजामि बन्धुतावचो विस्तन्मा पितुर्गोतमादन्वियाय द्वन्नो अस्य वचसस्येद्दिहोदर्यविष्टसुकृतोदमूनाः अस्वप्नजस्तरणयः सुजेवा अतन्द्रासो मृगा अश्रमिष्टाः ते वायवः सद्रियञ्चो निषद्याग्ने तवनः पान्त्वमूर ये वायवो मामदेयन्ते अग्ने पश्यन्तो अन्धन्तुरिदादरक्षन् प्ररक्षतान् सुकृतो विश्ववेदादिप्सन्त इत्रिभवो नाहदेवुः त्वया वैगुंसदन्यस्कोदास्तव प्रणीत्यश्यामवाजान् उवाशकुंसासूदय सत्यदादेनुष्टुया कृणुह्यक्रयान् अयाते अग्ने समिधा विधेम प्रदिस्तोमगुं सस्यमानं गृहाय दहाशसो रक्षसः पाह्यस्मान् ध्रुवो निदो मित्रमहो अवद्यात् रक्षोहणं वाजिनवाजिकर्मिलित्रं प्रतिष्ठमुपयामि शर्म सिशानो अग्निक्रतुभिः समिद्धः स नो दिवासरिषः पातु नक्तम् विज्योतिषा बृहता वात्यग्निराभिर्विश्वानि गृणुते महित्वा प्रादेवीर्माया सहदे दुरे वाशिषीदे शृङ्गे रक्षसे विनिक्षे उदस्वानासो दिविषन्त्वग्ने स्तिग्मायुधा रक्षसे हन्तवाहु इन्द्रं वो विश्वदस्परिहामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रं नरो नेमदिदाह वन्ते यत्पार्यायुनजते धियस्ताः शूरो निशाता शवसश्चकान आगोमदिप्रजेवदात्मनः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रदानि द आवृणे अनुवेदायि मह इन्द्रियाय सत्रादे विश्वमनुद्रहत्ये अनुक्षत्रमनुसरो यजत्रेन्द्रदेवे विरनुते निषक्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिर्हदीर्घश्रुतम इन्द्रस्य कर्मो अदितिः आमासु पक्वमैरय आसूर्यमुं
रोहयो दिवि घर्मन्न सामन्तपदा सुवृत्तिर्जुष्टं गिर्वणसे गिरः इन्द्रमिद्गादिनो बृहदिन्द्रमर्के विरक्किणः इन्द्रं वाणीरनुषद गायन्ति त्वा गायत्रिणोच्चन्त्यर्कमर्किणः ब्रह्माणस्त्वाशतक्रतपुत्रपुंसमिव ये मिरे अगुम्भो मुचे प्रभरे मामनीषामोषिष्टदावन्ये सुमतिं गृणानाः इदमिन्द्रप्रतिहव्यं कृपाय सत्या सन्तु यजमानस्य कामाः विवेशयन्वा दिशना जजानस्तवै पुरापार्यादिन्द्रमन्नः अगुम्भसो यत्र वीपरद्यदानो नावेवयान्तमुपयेह वन्दे प्रसम्राजं प्रथममध्वराणामगुम्भो मुचं वृषभं यज्ञीयानाम् अपान्नपादमश्विना हयन्तमस्मिन् नर इन्द्रियं दत्तमोजः विनयेन्द्रमृदो जहिनी चायच्च पदन्यतः अधस्पदन्तमीं कृतियो अस्माकम् अविदासति इन्द्रक्षत्रमभिवाममोजो जायता वृषभचर्षणीनाम् अपानुतो जनममित्रयन्तमुरुं देवेभ्यो अगृणोरुलोकम् गृहो न भीमः कुचरो गिरिष्टापरावसहाजगामा परस्याः सुषकुंसकुंसाय पविन्द्रदिग्मं विशत्रून् दाडिविवृतोऽनुदस्व विशत्रून् विवृतोऽनुदस्य हनूरुज विमन्युमिन्द्रभावितो मित्रस्याभिदासतः त्रातारमिन्द्रमवितारमिन्द्रकं हवे हवे सुरगुं शूरमिन्द्रम् उभेशक्रं पुरुहूतमिन्द्रः स्वस्ति नो भगवादात्मिन्द्रः मादे अस्यादुं सरसावन्परिष्टावगाय भूमहयोः परादै प्रायस्वनो विगे विर्वरुदैस्तव प्रियासः सूरिषु श्याम अनवस्ते रथमश्वाय तक्षन्त्वष्टा वज्रं पुरुहूतद्युमन्तम् ब्रह्माण इन्द्रं महयन्तो अर्कैरवर्धयन् हनये हन्त बाहु वृष्णे यच्चे वृषणो अर्कमच्चानिन्द्र अग्रावाणो अदितिः सजोषाः अनश्वासो ये पवयो रथा इन्द्रेशिता अभ्यवर्तन्त तस्यून् यथेन्द्रभयामहे ततो नो अभयं कृति मघवञ्चक्तितव तन्न ऊदये विद्विषो विमृतो जहि स्वस्तिदा विशस्पतिर्वृत्रः विमृतो वशी वृषेन्द्र पुरयेतु न स्वस्तिदा अभयङ्करः महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवाकरोतु आत्मानं योऽस्मान् वेष्टि सजोषा इन्द्र सकनो मरुद्भिः सोमं पिबविद्रहं शूरविद्वान् जयिशत्रुगुम्रमृतो नुदस्वाथा वयं कृणुहि विश्वतो नः ये देवा पुरःसदोऽग्निनेत्रा दक्षिणसदो यमनेत्रा पश्चात् सदसवितृनेत्रा उत्तरसदो वरुणनेत्रा उपरिषदो बृहस्पतिनेत्रा रक्षो हनस्तेन पान्तु तेनो वन्तु देभ्यो नमस्तेभ्यः स्वाहा अग्नये रक्षोऽग्ने स्वाहा यमाय सवित्रे वरुणाय बृहस्पतये दुवस्वते रक्षोऽग्ने स्वाहा अग्निरायुष्मान् सवनस्पतिभिरायुष्मान् तेन त्वायुषायुष्मन्तं करोमि सोम आयुष्मान् स्वोषधीभिर्यज्ञायुष्मान् सदक्षिणाभिर्ब्रह्मायुष्मत्तद्ब्राह्मणैरायुष्मद्देवा आयुष्मन्तस्तेन तेनायुष्मन्तस्तेन त्वायुषायुष्मन्तं करोमि यावामिन्द्रावरुणाय तव्यातनूस्तये मम कुम्भसो मुञ्चतं यावामिन्द्रावरुणा सरस्या रक्षस्या तेजस्या तनूस्तये मम कुम्भसो मुञ्चतं यो वामिन्द्रावरुणा वस्नौ सामस्तं वामेतेनावयचे यो वामिन्द्रावरुणा द्विपात्सु पशुषु चतुष्पात्सु गोष्ठे गृहे स्वप्सोषधीषु वनस्पतिषु सामस्तं वामेतेनावयचे अग्ने यशस्वी यशसे मम प्रयेन्द्रावतीमवचितिमिहावः अयं मूर्धा परमेष्टि सुवर्चा समानानामुत्तमश्लोको अस्तु भद्रं पश्यन्तु वसेदुरग्रे तपो दीक्षां ऋषयस्तु वर्विदः ततः क्षत्रं बलमोजश्च जातं तदस्मै देवा अभिसन्नमन्तु धाता विधाता परमोदसन्दृक् प्रजापतिः परमेष्टि विराजा स्तोमासन्दातुं सिरिमिदो महापुरे तस्मै राष्ट्रमभिसन्नमाम अभ्यावर्तत्वमुपमेत साकमयगुं शास्त्राधिपतिर्वो अस्तु अस्य विज्ञानमनुसगुं प्रपत्वमिमं पश्चादनुजीवातु सर्वे
सरसपूर्जो नाम स इदं ब्रह्मक्षत्रं पादुता इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहादाभ्य स्वाहा सगुंहितो विश्वसामा सूर्यो गन्धर्वस्तस्य मरीचयो सरस आयुः सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यः सरसो वेयुरयो गुज्जुः सुपर्णो यज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तवा प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य सामान्यः सरसो वह्नयैशिरो विश्वप्रजावादो गन्धर्वस्तस्यापो सरसो मुदा भुवनस्य पदे यस्य तौपरि गृहा इह च स नो रास्वाद्यानिगुं रायस्वोषगुं सुवीर्यगुं संवत्सरीनागस्वस्तिम् परमेश्वरिवतिर्मृत्युर्गन्धर्वस्तस्य विश्वमप्सरसो भुवस्सुक्षुतिस्सुभोतिर्भद्रकत्सुवर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युतो सरसो रुचो दूरे हेतिर्मृडयो मृत्युर्गन्धर्वस्तस्य प्रजा अप्सरसो वीरुवच्चारुकृवणकाशी कामो गन्धर्वस्तस्यादयो सरसशोषयन् वीर्नाम स इदं ब्रह्मक्षत्रं पादुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहाताभ्य स्वाहा स नो भुवनस्य पदे यस्य तौपरि गृहा इह च गुरुब्रह्मणेऽस्मै क्षत्राय महिशर्मयश्च नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिविजेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषो येषामप्सु सतकृतन्तेभ्यः सर्पेभ्यो नमः या ऋषभो या दुदानाना ये वा वनस्पतिगुंरनो ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः अयं पुरो हरिकेशः सूर्यरश्मिस्तस्य रथकृतस्य रथौजाश्च सेनानि ग्रामण्यौ पुञ्जिकस्थला चाप्सरसो यातुदाना हेति रक्षागुं सिप्रहेतिरयं दक्षिणा विश्वकर्मा तस्य रथस्मरश्च रथे चित्रश्च सेनानि ग्रामण्यौ मेनका च सरजन्या चाप्सरसो दंष्णवः पशवो हेति पौरुषेयो पदप्रहेतिरयं पश्चात् विश्वव्यचास्तस्य रथप्रोतश्च समरथश्च सेनानि ग्रामण्यौ प्रलोचन्ति चानुलोचन्ति सरसौ सर्पाहेतिर्व्याघ्रा प्रहेतिरयमुत्तरात् संयत्कसुस्तस्य सेनश्च सुषेणश्च सेनानि ग्रामण्यौ विश्वाची च विदाची चाप्सरसो वापो हेतिर्वातप्रहेतिरयमुपदिर्वाक्पसुस्तस्यारिष्टनेमिश्च सेनानि ग्रामण्या उर्वशी च पूर्वचित्तश्चाप्सरसो विद्युत्तेतिरवस्फूर्जन् प्रहेतिस्तेभ्यो नमस्ते नो मृडयन्तु देयं दुष्मो यश्च नो द्वेतिलं भोजं मे ददामि आशिष्टिशानो वृषभो न युग्मो गणागणक्षोभनश्चर्षणीनां सङ्क्रन्दनो निमिष एकवीरः शतकं सेना अजयत्साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना युक्कारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयतत्सहत्वं युधो नरैषुहस्तेन वृष्णाः सैषुभस्तैषनिषङ्क्यभिर्वशी सर्गस्रष्टासयत इन्द्रो गणेन सगुं सृष्टजित्सोमपापाहुषद्योर्नुदन्वा प्रदीदा विरस्ताः बृहस्पते परिधीया रथेन रक्षोहामित्रागुम् अपपादमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेत्य विदारदानां गोत्रविदं गोविदं वज्रवाहुं जयन्तमच्म प्रवृणन्तमोजसा इमगुं सजाता अनुवीरयद्वमिन्द्रगुं सखायोनुसगुं रवद्वम् बलविज्ञायस्तविरप्रवीरसहस्वान् वाजी सहमानमुग्रः अभिवीरो अभिसत्त्वा सहोजा चैत्रमिन्द्रवतमादिष्टगोविद अभिगोत्राणि सरसा गाहमानो दायो वीरः शतमन्युरिन्द्रः दुःशबलप्रदनाषाढयुज्योऽस्माकं सेना अवतु प्रयुत्सु इन्द्रहासान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिमञ्जलीनां जयन्तीनां मरुतो यन्पग्रे इन्द्रस्य विष्णो वरुणस्य राज्य आदित्यानां मरुतागुं शरद उग्रम् महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेषु अस्माकं यायिषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्तु अस्मानुदेवा अवताहवेषु उद्धर्षेमभवन्नायुधान्युसत्त्वनां मामकानां महागुंसि उत्कृत्रहन् वाजिनां चेतामेतु घोषः उपप्रेतजगदानरस्थिरावः सन्तु बाहवः इन्द्रो वशर्म यच्छत्वना दृश्या यथा सद
अवशिष्टा परापदशरव्ये ब्रह्मशकुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोचिषः मर्माणि ते मर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् गुरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र मित्रः विश्वाः शर्म यच्छतु शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञातृश्च मे श्रूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मृदञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे ममाग्ने वच्चो विहवेश्वस्तु वयं त्वेन्दानास्तनुवंपुषेम मह्यन्नमन्तां प्रतिशतस्रस्त्वयाध्यक्षेण पृतनाजयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगो ममस्तु मह्यं वातपवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मय्याशीरस्तु मयि देवभूतिः दैव्याहोतारावनिषन्त पूर्वे रिष्टास्यामतनुवा सुवीराः मह्यं यजन्तु मम यानि हव्याकूतिः सत्या मनसो मे अस्तु येनो मानिकां करमर्चनाहं विश्वे देवासो अधिवोचरामि देवी षडुर्वीरुणक्नोद विश्वे देवासैह वीरयध्वम् माहास्महि प्रजया मातनोभिर्मारधामद्विषते सोमराजन् अग्निर्मन्युं प्रतिनिधन् पुरस्ताददब्धो गोपा परिवारिणस्त्वम् प्रत्यञ्चो यन्तु निकुतः पुनस्ते महिषान् चित्तं प्रभुदा विनेशत् धाताधातॄणां भुवनस्य यस्पतिर्देवगुं सवितारमभिमाविशालम् इमयज्ञमश्विनो वा बृहस्पतिर्देवापान्तु यजमानं यर्तात् गुरुव्यशानो महिषः शर्मयगुं सदस्मिन् हवे गुरुहूतः पुरुक्षो प्रजायै हर्यश्वमृडेन्द्रमानो रीरिशोमापराधाः येन सपत्ना अपदे भवद्विन्द्राग्निभ्यामवबाधा महेतान् वसवो रुद्रा आदित्या उपरि स्पृशं मोग्रं चेद्दारमधिराजमक्रन् अर्वाञ्चमिन्द्रमुदो हवामहे योगो जिद्दनजिदश्वजिद्यः इमन्नो यज्ञं विहवे जुषस्वास्य कुर्मो हरिवो मेदिनन्वा अग्नेर्मन्वे प्रथमस्य प्रचेदसोऽयं पाञ्चजन्यं बहवः समिन्ददे विश्वस्यां विशिप्रविश्वागुं समीमहे सनो मुञ्चत्वगुंहसा यस्येदं प्राणं निमिषत्यजेत यस्य जातं जनमानं च केवलं स्तौं यज्ञिन्नादितो जोहवीमि सनो मुञ्चत्वगुंहसा इन्द्रस्य मन्ये प्रथमस्य प्रचेदसो वृत्रग्नस्तो मा उपमा उपादुः यो दाशुसुकृतो हवमुपगन्तासनो मुञ्चत्वगुंहसा यस्सङ्ग्रामण्ययति संवशी विवेयः पुष्टानि सगुं सृजति त्रयाणि स्तोमीन्द्रन्नादितो जोहवीमि सनो मुञ्चत्वगुंहसा मन्वेवां मित्रावरुणातस्य वित्तगुं सत्योजसा गुंहणाय निमृतेते या राजानगुं सरतं यादवुग्रादानो मुञ्चतमागतः यो वागुं रतरुजुरश्मि सत्यधर्मामिदुश्चरन्तमुपयादिदूषयन् स्तौमि मित्रावरुणानादितो जोहवीमितौ नो मुञ्चतमागतः वायोः सवितुर्विदधानि मन्महे यावात्मन्मद्विवृतो यौ च रक्षतः यौ विश्वस्य परिभूबभूवधुस्तौ नो मुञ्चतमागतः उपश्रेष्ठान आशिषो देवयोर्धर्मे अस्तिरन् स्तौमि वायुगुं सवितारन्नादितो जोहवीमितौ नो मुञ्चतमागतः रतीतमौ रतीनामह्वभूतयेषु भङ्गमिष्टौ सुयमे विरश्वैः ययोर्वान् देवौ देवेश्वरिशतमोजस्तौ नो मुञ्चतमागतः यतया तन्मगतुं सूर्यायास्ति चक्रेण सगुं सदमिच्यमानौ स्तौमि देवापश्विनो नादितो जोहवीमितौ नो मुञ्चतमागतः मरुतां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशून्हुरे सुयमानूतये तेनो मुञ्चत्वेन सह दिग्ममायुधं वीडितगुं सहस्वद्दिव्यगुं शब्दप्रदनासु जिष्णो स्तौमि देवान् मरुतो नादितो जोहवीमि तेनो मुञ्चत्वेन सह देवानां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे
आशूनुवे सुयमानूतये तेनो मुञ्चन्वेन सह यदिदं मा विशोचति पौरुषेयेन दैव्येन स्तौमि विश्वान् देवान्नादितो जोहवीमि तेनो मुञ्चन्वेन सह अनुमोद्यान्मदिरन्मदे त्वं वैश्वानरो न ऊर्जा पृष्ठो दिवि अप्रदेतामि ते विरोजो वीर्ये प्रतिष्ठे अभवतां वसूनां स्तौमिद्या वा पृथिवीनादितो जोहवीमि तेनो मुञ्चतमहंसः उर्वीरोदसी वरिवक्रणोदं क्षेत्रस्य पत्नी अधिनो ब्रूयादम् स्तौमिद्या वा पृथिवीनादितो जोहवीमि तेनो मुञ्चतमहंसः यत्ते वयं पुरुषत्राय विश्वाविद्वागुं सच्चर्मा गच्छनागः कृतीश्वस्मागुम् अधिधेरनागाव्येनागुं शिशिष्टतो विश्वगग्ने यदा तत्पसो गौर्यञ्चित्पदिशितामुञ्चदाय चत्राः एवात्मस्मत्प्रमुञ्चाव्ययुम् अप्रातायज्ञे कृतरान्न आयुः समीचीनामासि प्राचीदिक्तस्यास्ते अग्निगतिपतिरसितो रक्षितायश्चाधिपतिर्यश्च गोप्ताभ्यां नमस्तौ नो मृडयतां तेयं दुष्मो यश्च नो द्वेष्टितं वाञ्चम्बे ददां योजस्विनीनामासि दक्षिणादिक्तस्यास्ते इन्द्रोऽधिपतिः प्राचीनामासि प्रतीचीदिक्तस्यास्ते सोमोऽधिपतिः स्वजो प्रस्तावानामासु दीचीदिक्तस्यास्ते वरुणोऽधिपतिस्थिरश्चराजीरधिपत्नीनामासि गृहरीदिक्तस्यास्ते बृहस्पतिरधिपतिश्वित्रो वशिनीनामासि यं दिक्तस्यास्ते यमोऽधिपतिः कल्माषग्रीवो रक्षितायश्चाधिपतिर्यश्च गोप्ताभ्यां नमस्तौ नो मृडयतां तेयं दुष्मो यश्च नो द्वेष्टितं वाजलभे ददामि एतयो नामस्ततेषां वः पुरो गृहा अग्निर्वैषवः सलिलो निहित्वा नामस्ततेषां वो दक्षिणा गृहा पितरो वैषवः सकरो वज्रिणो नामस्ततेषां वः पश्चाद्गृहा स्वप्नो वैषवो गह्वरो वस्तावानो नामस्ततेषां वः उत्तराद्गृहा आपो वैषवः समुद्रोऽधिपतयो नामस्ततेषां वः परिगृहा वर्षं वैषवो वस्वान् क्रव्या नामस्तपाप्तिवास्तेषां बलिहर्गृहा अन्नं वैषवो निमिषो वातनामं तेभ्यो वो नमस्ते नो मृडयत नेयं विष्णो यश्च नो द्वेष्टितं भोजम्बे ददामि शतायुधाय शतवीर्याय शतोदये भीमादिशाहे शतं यो नः शरदो अजीता इन्द्रो नेषदति दुरितानि विश्वा ये चत्वारः पदयो देवयाना अन्तराध्या वा पृथिवी वियन्ति तेषां यो अज्ञानि मजीतिमाः तस्मै नो देवा परिदद्देह सर्वे ग्रीष्मो हेमन्त उत नो वसन्तः शरद्वर्षासु नो अस्तु तेषां ऋतूनागुं शरदार्धानां विवादयेषामभये स्याम इरुवत्सराय परिवत्सराय संवत्सराय कृणुता बृहन्नमः तेषां वयगुं सुमतौ यज्ञियानां जोगजीता अहदा स्याम भद्रान्नश्रेयसमनैष्टदेवास्मयावसेन समशीमयित्वा स नो मयो भूः पितो आविशस्व सन्तोकाय तनुवे स्यो नः भूतं भव्यं भविष्यत्वषट् स्वाहा नमः सामययुर्वषट् स्वाहा नमो गायत्री त्रिशुर्जगदीवषट् स्वाहा नमः पृथिव्यन्तरिक्षं द्यौर्वषट् स्वाहा नमोऽग्निर्वायुः सूर्यो वषट् स्वाहा नमः प्राणो व्यानो पानो वषट् स्वाहा नमोऽन्नन्विषवृष्टिर्वषट् स्वाहा नमः पिता पुत्र पौत्रो वषट् स्वाहा नमो भूर्भुवः सुवर्वषट् स्वाहा नमः भगवते शोभश्रितं तद्विरश्चर्यनावति अर्धाहगोर्मन्वद नामत्वश्रुवीच्यम् इन्द्राचन्द्रमसो गृहे इन्द्रविद्वादिनो बृहद् इन्द्रमप्येभिरग्निनः इन्द्रमवाणीरभूषद इन्द्रविद्वयोष्टः समिश्र आवचोरुजाः इन्द्रो वज्रीहिरण्ययः इन्द्रो दीर्घाय चक्षुषे आसूर्यं रोहयद्दिवि विभोगिरग्निमैवेत् इन्द्रराजेशो भव सहस्रप्रजनेश गुरुप्राविरुदिभिः तमिन्द्रं वादयामसि महेन्द्राय हन्तवे सदृशाक्षवो भूवत् इन्द्रस्सतामने कृतः ओजिष्ठस्तवलेहितः युग्मीश्वोऽपि सौम्यः
गिरावज्रो न संवृतः सबलो नवच्युतः वक्षुरुद्रो अस्तुतः चक्षुषो हेते मनसो हेते वाचो हेते ब्रह्मणो हेते यो माकायुरविदासति तमग्ने मेन्या मेनीन्द्रणो यो मा चक्षुषा यो मनसा यो वाचा ब्रह्मणा कायुरभिदासति तया आग्ने त्वं मेन्या अमुम मेनीन्द्रणो यत्किञ्चासो मनसा यच्च वाचा यज्ञे जुहोति यजुषा हविर्भिः तन्मृत्युर्निवृत्त्या संविधानः पुरादिष्टादाहुधीरस्य हन्तु यादुदाना निर्वृतिरादुरक्षः ते अस्य ग्रन्थनुतेन सत्यम् इन्द्रेशिता आज्यमस्य मत्नन्तु मातत्समृद्धिरसौ करोति अन्मिदेहं कृतकुं हविः यो मे घोरमचीकृतः अपाञ्चौत उभौ बाहु अपनह्यां यास्यमिते बाहु अपनह्यां यास्यम् अग्नेर्देवस्य ब्रह्मणा सर्वं देवधिशं कृतं पुरामुष्यवशत्कारात् यज्ञं देवेषु न स्मृति स्विष्टमस्माकं भूयात् मास्मान् प्रापन्नरादयः अन्तिदूरे सतो अग्ने भ्रातृव्यस्याभिलासतः वशत्कारेण वज्रेण कृत्यागुं हन्विकृतामहं यो मानक्तं दिवा सायं प्रातश्चान्नो निदीयति अध्यात्मिन्द्रवज्रेण भ्रातृव्यं वादयामसि प्राणो रक्षति विश्वमेतद् गिर्यो भूत्वा बहुधा बहूनि सैत्सर्वं व्यानशे यो देवो देवेषु विभूरन्तः आवृदूता क्षेत्रियप्रवत्पृषा तमित्प्राणं मनसोपशिक्षत अग्रं देवानामिदमत्तु नो हविः मनसश्चिद्वेदं भूतं भव्यं च गुप्यते तद्धि देवेष्वग्र्यम् आनयेतु पुरश्चरं सह देवैरिमगुं हवम् मनश्रेयसि श्रेयसि कर्मणि यज्ञपतिन्ददत् जुषसां देवाहितगुं हविः विराट् देवी पुरोहिता अव्यवाडनपायिनी यया रूपाणि बहुधा वदन्ति पेशागुंसि देवाः परमे जनिश्रे सा नो विराडनवस्फुरन्ति वाग्देवी जुषसामिदगुं हविः चक्षुर्देवानां ज्योतिरमृते न्यक्तम् अस्य विज्ञानाय बहुधा निदीयते तस्य सुन्नमशीमहि मानो आसीत् विचक्षणम् आयुर्नः प्रदीर्यताम् अनन्ताः चक्षुषा भयम् जीवाज्योतिरशीमहि सुवर्ज्योतिरुदामृतम् श्रोत्रेण भद्रमुदशृण्वन्ति सत्यम् श्रोत्रेण वाचं बहुतोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वादिश आशृणोमि येन प्राच्या उददक्षिणा प्रतीच्यै दिशः शृण्वन्त्युत्तरात् तदिश्रोत्रम् बहुतोद्यमानम् अनाननेमि परिसर्वम् बभूव सिंहे व्याघ्रव्याब्दाकौ विशिरत्नौ ब्राह्मणे सूर्येया इन्द्रय्या देवी सुभगा जजान सा नागन्वर्चसा संविधाना या राजन्येतु नभावायतायाम् अश्वस्य क्रन्ध्ये पुरुषस्य मायौ इन्द्रय्या देवी सुभगा जजान सा नागन्वर्चसा संविधाना या हस्तिनि द्वीपिनि या हिरण्ये त्रिशिरश्वेषु पुरुषेषु गोषु इन्द्रय्या देवी सुभगा जजान सा नागन्वर्चसा संविधाना रथे अक्षेषु वृषभस्य वादे पर्जन्ये वरुणस्य शुष्मे इन्द्रय्या देवी सुभगा जजान सा नागन्वर्चसा संविधाना राडसि विराडसि सम्राडसि स्वराडसि इन्द्राय त्वा तेजस्वते तेजस्वन्तर्गश्रीणामि इन्द्राय त्वोजस्वतोजस्वन्तर्गश्रीणामि इन्द्राय त्वा पयस्वते पयस्वन्तर्गश्रीणामि इन्द्राय त्वायुष्मद आयुष्मन्तर्गश्रीणामि तेजोसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्वच्चिरो अस्तु मे तेजस्वान् विश्वतः प्रत्यङ्ग तेजसा संविवृद्धिमा ओजोऽसि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्चिरो अस्तु मे ओजस्वान् विश्वतः प्रत्यङ्ग ओजसा संविवृद्धिमा पयोऽसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्चिरो अस्तु मे पयस्वान् विश्वतः प्रत्यङ्ग पयसा संविवृद्धिमा आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्चिरो अस्तु मे
आयुष्मान् विश्वतः प्रत्यङ् आयुषा संविवृद्धिमान् इममग्न आयुषे वर्चसे कृति वेदं वेदो वरुणसोमराजन् मा देवा आस्मा अदिते शर्म यच्च विश्वे देवा जलदश्चिर्यदासते आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि ययो वातो मनोजवा यदा क्षरन्ति सिन्धवः तासां त्वा सर्वा साधुं वृषा अभिषिञ्चामि वर्चसा समुद्र इवासि गम्मनाः सोम इवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभुः अपायो द्रवणे रसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय कूर्मौ रसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्टैः प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि अहमस्मि प्रथमजातस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो मा ददाति स देवमावाः अहमन्नमदन्तमस्मि पूर्वमग्नेरभिदहत्यन्नम् यत्तौ आसादे अहमुत्तरेषु व्याक्तमस्य पशवः सुषमम् पश्यन्ति धीरा प्रचलन्ति पाकाः जहाम्यन्यं न जहाम्यन्यम् अहमन्नं वशमिच्छरामि समानमर्थं पर्येऽपि भुञ्जते को मामन्नं मनुष्योदयेत पराके अन्नं निहितं लोकयेतत् विश्वैर्देवैः पितृभिर्गुप्तमन्नं यदद्यते लुप्यते यत्परोप्यते शततमीशा तनूर्मे बभूव महान्तौ चरौ सकृद्बुद्धेन वप्रौ पिबं च पृष्टीं च साकं तत्संपिबन्तो न मिनन्ति वेदसः नैतद्भूयोपवति नोकनीयः अन्नं प्राणमन्नमपानमाहुः अन्नं मृत्युन्तमुजीवातुमाहुः अन्नं ब्रह्माणो जलसं वदन्ति अन्नमाहुः प्रजननं प्रजानाः मोहमन्नं विन्दते अप्रचेताः सत्यं ब्रवीमि वदैत्सदस्य नाद्यमनं पृष्यति नो सखायम् केवलाको भवति केवलादि अहं मेघस्तनयन् वर्षन्नस्मि मामदन्त्यहमद्गन्यान् अहं सदृतो भवामि मदादित्यादि सर्वे रवन्ति देवीं वाचमजनयन्ते त्वाल्पदन्ति अनन्तामन्तादिनिर्मितां महीं यस्यां देवा अददुर्भोजनानि एकाक्षरान् पिबतां षट्पदान् च वाचं देवा उपजीवन्ति विश्वे वाचं देवा उपजीवन्ति विश्वे वाचं गन्धर्वा पशवो मनुष्याः वाची मा विश्वा भुवनान्यर्पिता सा नो हवञ्जुषतामिन्द्रवत्नी वाक्क्षरं प्रथमजातस्य वेदानां मातामृतस्य नाभिः सा नो जुषाणोपयज्ञमागात् अवन्ती देवी सुभवामे अस्तु यामृषयो मन्त्रकृतो मनीषिणः अन्वैक्षन् देवास्तवसाश्रमेण तां देवीं वाचमुम् अभिषाय जामहे सा नो ददातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गृहात्रीणि निहितान्येवयन्ति दुरीयं वाचो मनुष्या वदन्ति श्रद्धया समिध्यते श्रद्धया विन्दते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियकृश्रद्धे ददतः प्रियकृश्रद्धे दिदासतः प्रियं भोजेषु यज्ञसु इदं मौदिदं कृति यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्ञसु अस्माकमुदिदं कृति श्रद्धां देवा यजमानाः वायुगोपा उपासते श्रद्धागुं हृदययाकूत्य श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परि श्रद्धागुं सूर्यस्य निमृजि श्रद्धे श्रद्धापये हमाः श्रद्धा देवानधिवस्ते श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरम् अविशा वर्धयामसि ब्रह्मज्ञानं प्रथमं पुरस्तात् विशीमतः सुरुचो वेनावः सवग्न्या उपमा अस्य विष्टाः सदश्च योनिमसदश्च विवः पिता विराजामृषवोरयीनाम् अन्तरिक्षं विश्वरूप आविवेश कमर्कैरभ्यच्छन्ति वत्सम् ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवान् जनयत्
ब्रह्म विश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन् इमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठं तेन कोऽर्हति स्पर्धितुं ब्रह्मन् देवास्त्रयस्त्रिपुंसते ब्रह्मन्निन्द्र प्रजापति ब्रह्मणः विश्वा भूतानि नावीवान्तः समाहिता चतस्र आशा प्रचरन्त्वग्नयः इमन्नो यज्ञन्नयतु प्रजानन् कृतं बिम्बन् नजरगुं सुवीरम् ब्रह्म समिद्भवत्याहुतीनाम् आगावो अग्रन्नुतभद्रमग्रन् सीदन्तु गोष्ठे रणयन्तस्मै प्रजापति गुरुरुवाहिः स्युः इन्द्राय पूर्वे ऋषसौधानाः इन्द्रो यज्वने प्रणते च शिक्षति उभेत्तदादिनः स्वमुषायति भूयो भूयो रैविदस्य वर्धयन् अभिन्ने इन्द्रे ददाति देवयम् नदानशन्ति नदा अर्वाः गावो बहो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य पक्षः इमाया गावः सजनास इन्द्रः इच्छामि दृढा मनसा जिदिन्द्रम् यूयं गावो मेदयता कृशञ्चित् अश्लीलञ्चित् कृणुता सुप्रतीकम् भद्रं गृहं कृणुत भद्रवाच बृहद्गोपय उच्यते सभासु प्रजापति सूर्यवसं वृषन्तीः शुद्धा अवस्त्रबाणे विभन्तीः मावस्ते नीशमाकशपुंसः परिवो हेति रुद्रस्य भृञ्जात् उभेदमुपवर्चनम् आशुगोषुपपृच्छताम् उपर्षवस्य रेतसि उभेन्द्र तव वीर्ये सूर्या चन्द्रमसा विश्ववृत्तमा महत् तेजो वसुमद्राजतो दिवि सामात्मानाचरतः सामचारिणाः एयोर्वृतन्नमने जातुदेवयोः उभावन्तो वैयादान्याः दिवो न रश्मीकस्तनुतो व्यन्नवे उभा भुवन्ति भुवना कविक्रतु सूर्यान् चन्द्राचरतो हतामति परीद्युमद्विश्वपिता उभा दिवः सूर्या उभा चन्द्रमसा विचक्षणा विश्ववारा परिवो वापरेण्य तानो वदं मतिमन्तामहिव्रता विश्वपरै प्रतरणातरन्ता सुवर्पिता दृशे भूरिरश्मि सूर्या हि चन्द्रा वसुद्वेषु दर्शता मनस्विनो भानुशरतोऽनुसन्धिमम् अस्य श्रवो नद्यः सप्तविप्रति व्यापाक्षामा पृथिवी दर्शतं बहु अस्मे सूर्या चन्द्रमसा विचक्षे षड्डेकमिन्द्रचरतो विचर्दुरम् पूर्वापरञ्चरतो माययेतौ शिशु क्रीडन्तौ पर्यातो अध्वरम् विश्वान्यो भुवना विशष्टे ऋतूनन्यो विदज्जायते पुनः हिरण्यवदनाश्रिय पावकाया साधुं राजा यासां देवा शिवेन माचक्षुषा पश्यत आपो भद्रा आदित्पश्यामि नासदासीन् नो सदासीन् तदानीम् नासीद्रजो नो व्योमा परोयते इमावरी वक्वकस्य शर्मन् अम्बक्किमासीत् ग्रहणं गभीरम् न मृत्युरमृतन्तरिण रात्र्या अन्न आसीत् प्रकेतः आनीतवादग्रस्वतया तदेकम् तस्मात् धान्यन्न परकिञ्चनास तम आसीत् तमसा गूढमग्रे प्रकेतम् शरीरं सर्वमायुधम् दुच्चेनापोहितं यदासीत् तमसस्तन्महिना जायतैकम् कामस्तदग्रे समवर्तताधि मनसोरेतः प्रथमं यदासीत् ततो बन्धुमसति निरविन्दन् हृदि प्रदीश्या कवयो मनीषा तिरश्चीनो विदतो रश्मिरेषाम् अरस्विदासी दुर्मरिष्विदासी वेदोदा आसन् महिमान आसन् सुधा अवस्था प्रयति परस्तात् गो अद्धा वेदकैः प्रवोचत् कुत आजादा कुत इयं सृष्टिः अर्वा देवा अस्य विसर्जनाय अथा गो वेद यथा बभूव इयं सृष्टिर्यथा बभूव यदि वा ददे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अङ्गवेद यदि वा न वेद किग्विद्वनङ्गवसृक्षासीत् यतोऽद्या वा पृथिवी निष्ठचक्षुः मनीषिणो मनसा पृच्छते तत् यदद्यतिष्ठद्भुवनानि धारयन् ब्रह्मवनं ब्रह्म सवृक्ष आसीत् यतोऽद्या वा पृथिवी निष्ठचक्षुः मनीषिणो मनसा बिभ्रवीमिव ब्रह्माद्यतिष्ठद्भुवनानि धारयन्
प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातरचित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिम् प्रातः सोममुदरुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमधिदेव्यो विदत्ता आग्रश्चित्यं मन्यमानस्तुरश्चित् राजा चित्यं भगं पक्षीत्याह भगप्रणेतर्भगसत्यराजः भगेमां धियमुदवदन्नः भगप्रणोदनेगो विरश्वैः भगप्रणविर्भुवन्तस्याम उदेदानी भगवन्तस्याम उदप्रविद्वौतमध्ये अन्नाः उदोदिता भगवन् सूर्यस्य वयं देवानागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवाः तेन वयं भगवन्तस्याम तद्वावरसर्वयुज्यो हवीमि समो भगपुर एताववेह समद्वरायोषसो नमन्त तदिग्रावेव शुचये पदाय अर्वाचीनं वसुविधं भगन्नः तदभिवाश्वावादिनः आवहन्तु अश्वावतीर्गोमतीर्नौषासः वीरवती सदमुच्चन्तु भद्राः कृतन्तु हाना विश्वतः प्रवीणाः यूयं पाद स्वस्तिभिः सदा नः अग्निर्नः पादु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अभिरासञ्जुहोदन यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वाभुवनानि सर्वाः स कृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविदे दधातु प्रजापते रोहिणी वेदुपत्नीः विश्वरूपा बृहती चित्रभानु सा नो यज्ञस्य सुविदे दधातु यथा जीवेम शरदः सवीराः रोहिणी देव्युजगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमाना प्रजापतिं हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् सोमोराजां मृगशीर्षेण आगन् शिवनक्षत्रं प्रियमस्य धाम आप्यायमानो बहुधा जनेषु प्रेतप्रजां यजमाने ददातु यत्ते नक्षत्रं मृगशीर्षमस्ति प्रियगुं राजन् प्रियतमं प्रियाणां तस्मै ते सोमः हविषा विधेम शन्नयेदिद्विपदेशं चतुष्पदे आत्रया रुद्रप्रथमानयेति श्रेष्ठो देवानां पतिर्दियानां नक्षत्रमस्य हविषा विधेम मानप्रजाकुम्भीरिशमोदवीरान् एति रुद्रस्य परिणो वृणक्तु आद्रा नक्षत्रं जुषदागुं हविर्नः प्रमुञ्चमानौ दुरितानि विश्वा अपाकशकुं सन्नुदतामरातिं पुनर्नो देव्यस्पृणोतु पुनर्वसूनः पुनरेतां यज्ञं पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा यजामः एवान देव्यर्वा विश्वस्य भर्त्री जगतः प्रतिष्ठा पुनर्वसु हविषा वर्धयन्ति प्रियं देवानामप्येतुपादः बृहस्पति प्रथमं जायमानः तिष्ठन् नक्षत्रमपि सम्बभूव श्रेष्ठो देवानां पृतनासु जिष्णुः दिशोऽनु सर्वा अभयन्नो अस्तु तिष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधेतान् द्वेषो अभयं कृणुताम् सुवीर्यस्य पदयस्याम इदगं सर्वेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षयन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा अनुयन्ति कामम् तेभ्यः सर्वेभ्यो मधुमज्जुहोमि उपहूतापितरो ये मनासु मनोजवसस्य सुकृतस्य सुस्त्याः ते नो नक्षत्रे अपमागमिष्ठाः स्वदाभिर्यज्ञं प्रयजन्जुषन्ताम् ये अग्निदग्धाः ये पुल्लोकं पितरः क्षियन्ति याविश्च विद्मयागुमुचनः प्रविद्म मलासु यज्ञकं सुकृतञ्जुषन्ताम् गवाम्पतिः फल्गुनीनामसित्वम् तदग्निवन् वरुणमित्रचारु तद्वाभयं सनिकारकं सनीनाम् जीवा जीवन्तमुपसंविशेम ये नेमा विश्वा भुवनानि सञ्चिता यस्य देवा अनुसंयन्ति चेतः अन्यमा राजा जरस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति श्रेष्ठो देवानां भगवो भगासि तत्त्वा विदुः फल्गुनीस्तस्य विद्यात् अस्मभ्यं चक्रमजलकं सुवीर्यं गोमदश्ववधुवसन्तु देह भगवो प्रदाता भगैः प्रदाता भगवो देवी फल्गुनीराविवेश
अगस्येतं प्रसवङ्गमेव यत्र देवैः सदमादं मदेम आयातु देवस्य विदोपयातु हिरण्ययेन सुहृदारथेन वहनहस्तकं सुभगं विद्मनाभसं प्रयच्छन्तं पपुलिं पुण्यमच्च हस्तप्रयच्छत्रमृतं वसीयः दक्षिणेन प्रतिविग्नीमयेन दातारमध्यसविता विधेय यो नो हस्ताय प्रसुवाति यज्ञं त्वष्टा नक्षत्रमप्येति चित्रां शोकमुखसङ्गतिरोचमानां निवेशेन्नमृतान् मत्यागश्च रूपाणि विपुंसन् भुवनानि विश्वाः तन्न स्पष्टा तदु चित्रा विचष्टां तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्न प्रजां वीरवतीं समोदो गोविर्नो अश्वैः समनत्तु यज्ञं वायुर्नक्षत्रमप्येति दृष्ट्याः पशुगो वृषभोरोरुवाणः सवीरयन् भुवनामातरिष्वाः तन्नो वायुस्तदृष्ट्या शृणोतु तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्नो देवासो अनुजानन्तु कामं यथा तरे मधुरितानि विश्वाः दूरमस्मच्छत्रवो यन्तु भीताः तदिन्द्राग्नि गृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञं पश्चात् पुरस्तादवयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठा विन्द्राग्नि भुवनस्य गोपौ विजुषशतूरपवादमानौ अपक्षुदनुदतामरादिं पूर्णा पश्चादुदपूर्णा पुरस्ताद् उन्मत्यतः पौर्णमासीशिखाय तस्यां देवा अधिसंवसन्तः उत्तमेनाकैकमादयन्तां पृथिवी सुवर्चा युवतिः सजोषाः पौर्णमासुरगाक्षोपमानाम् आप्यायन्ति दुरितानि विश्वाः गुरुन्द्वान् यजमानाय यज्ञं विद्यास्महव्यै नमसोपसत्य मित्रं देवं मित्रदेयन्नो अस्तु अनुराधान् अभिषावर्धयन्तः शरञ्जीवेम शरदस्य वीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्रयेति पतिभिर्देवयानैः हिरण्ये हृदयेरन्तरिक्षे इन्द्रो ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रतूर्ये ददार तस्मिन् वयममृतं दुहानाः सुधन्तरे मधुरिन्दुरिष्यं पुरन्दराय वृषभाय कृष्णवे अषाढाय समानाय मीयुषे इन्द्राय ज्येष्ठा मधुमद्दुहाना पुरुञ्जुनो यजमानाय लोकं मूलं प्रजां वीरवतीं विधेय पराचेदुर्दिक्पराचा गोभिर्नक्षत्रं पशुभिः समक्तम् अहर्भूयात् यजमानाय मह्यम् अहर्नो अद्य सुविते ददातु मूलं नक्षत्रमिति वदन्ति पराचीं वाचा निवृत्तिं वदामि शिवं प्रजायै शिवमस्तु मह्यम् या दिव्या आपपयसा संबभूवुः या अन्तरिक्ष उदपार्थिवीर्याः या सामषाढा अनुयन्ति कामम् तान् आपश्यग्भिस्योना भवन्तु याश्च कूप्या याश्च नाद्याः समुद्र्याः याश्च वैशन्ति ऋतप्रासचीर्याः या सामषाढा मधुभक्षयन्ति तान् आपश्यग्भिस्योना भवन्तु तन्नो विश्वे उपशृण्वन्तु देवाः तदषाढाभिसंयन्तु यज्ञं तन्नक्षत्रं प्रददां पशुभ्यः कृषिर्वृष्टिर्यजमानाय कल्पतां शुभ्रा कन्या युवतयः सुरेशः कर्मकृतः सुहृदो वीर्यावतीः विश्वान् देवान् हविषा वर्धयन्तीः आषाढाकामुपयान्तु यज्ञं यस्मिन् ब्रह्मा वेदयः सर्वमेतत् अमुच लोकमिदमुच सर्वं तन्नो नक्षत्रमभिजित्य श्रियन्दरात् परिणीयमानम् उभौ लोकौ ब्रह्मणा सञ्चितेमौ तन्नो नक्षत्रमभिजित्विचष्टाम् तस्मिन् वयं पृतना सञ्जयेम तन्नो देवासो अनुजानन्तु कामम् शृण्वन्ति श्रोणाममृतस्य गोपाम् पुण्यामस्या उपशृणो विभाषम् महीं देवीं विष्णुपत्नीमयूर्याम् प्रदीचीमेनागुं हविषा यजामः त्रेधा विष्णुर्गायो चक्रमे महीन्द्रियं पृथिवीम् अन्तरिक्षं तच्छ्रोणैति श्रव इच्छमाना पुण्यग्रश्लोकं यजमानाय कृण्वति अष्टौ देवा वसवः सोम्यासः चतस्रो देवी रजराश्रविष्टाः ये यज्ञं पान्तु रजसः परस्तात् संवत्सरेण अमृतग्रस्वस्ति यज्ञं नः पान्तु वसवः पुरस्तात् दक्षिणतो भियन्तु श्रविष्टाः पुण्यं नक्षत्रमभिसंविशाम
मानो अरातिरकसंसागन् चन्द्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुं शतविशः वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः शतकं सहस्राभेषजानि दत्तः यज्ञन्नो राजा वरुणोपयातु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रं शतविशक्षुषाणां दीर्घमायुः प्रतिरद्भेषजानि अजैकवादुदरात् पुरस्तात् विश्वाभूतानि प्रतिमोदमानः तस्य देवाः प्रसंयन्ति सर्वे प्रोष्ठपदासो अमृतस्य गोपाः विभ्राजमानः समिधान उग्रः आन्तरिक्षमरुदरन्ध्यां तकुं सूर्यं देवमजमेकवादं प्रोष्ठपदासो अनुयन्ति सर्वे अहिर्बुद्धियं प्रथमानयेति श्रेष्ठो देवानामुतमानुषाणां तमकामनाः सोमवाः सौम्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वारैकमपि कर्मदेवाः प्रोष्ठपदासो वदन्ति ते बुद्धियं परिषद्यग्रस्तुवन्तः अहिगुं रक्षन्ति नमसोपसद्य पूषा रेवत्यन्ते दिवन्ताः पुष्टिपदी पशुभा वाजवस्त्यौ इमानि हव्या प्रयताजुषाणां सुखैर्नो यानैर्वयानां यज्ञं शूद्रान् पशून् रक्षतु रेवतीनः गावो नो अश्वागुम् अन्वेतु पूषा अन्नगुं रक्षन्तो बहुधा विरूपं वाजगुं सनुतानि यजमानाय यज्ञं तदश्विना पश्वैषोपयातां शुभङ्गविश्वौ शिलमे विरश्वैः स्वनक्षत्रगुं हविषाय चन्तौ मध्वासं भृक्तौ यजुषा समक्तौ यो देवानां विषजो हव्यवाहौ विश्वस्य दूतामृतस्य गोपौ तौ नक्षत्रं जुषाणोपयातां नमोऽश्विभ्यां कृणुमोऽश्वयुभ्याम् अवपाप्मानं भरणीर्भरन्तु तस्य वो राजा भगवान् चष्टां लोकस्य राजा महतो महानिः सुगन्धः पन्थामभयं कृणोतु यस्मिन् नक्षत्रे यमे राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रकं हविषायाम अवपाप्मानं भरणीर्भरन्तु निवेशनी सङ्गमनी वसूनां विश्वारूपाणि वसून्यावेशयन्ति सहस्रपोषकं सुभगातनानागन्वर्चसा संविधाना यत्ते देवा अदुर्भागये यमावास्ये संवसन्तो महित्वा सानो यज्ञं विप्रिहि विश्ववारे लयिन्नो देहि सुभगे सुवीरणम् नमो नमो विजायमानोन्नां केतुवृषसा मेत्यग्रे भागदेवेभ्यो विददात्यायं चन्द्रमाः स्थिरति दीर्घमायुः यमादित्या अदुंशुमाप्यायन्ति यमक्षितमक्षितयः पिबन्ति येन नो राजा वरुणो बृहस्पतिराप्यायन्तु भुवनस्य गोपाः ये विरूपे समनसा संमेयन्ति समानन्दन्तुं बहिराधनादे विभु प्रभु अनुभु विश्वतो हुवे ते नो नक्षत्रे अवमागमेदं वयं देवी ब्रह्मणा संविधानाः सुरत्नासो देववीतिन्ददानाः अहोरात्रे हविषा वर्धयन्तः अधिपाप्मानमधिमुक्त्यागमेम प्रत्युपदिश्यायति युच्छन्ति दुहिदादिवः अभो मही वृणुते चक्षुषा तमो ज्योतिष्कृणोति सूनरीः उदुश्रियाः सदते सूर्यः स च उद्यन्नक्षत्रमर्चिमत् तवेदुषोऽपिषि सूर्यस्य च संभक्तेन गमेमहि तन्नो नक्षत्रमर्चिमत् भानुमते च उज्जलत् उभयज्ञमिहागमत् प्रनक्षत्राय देवाय इन्द्रायेन्दुं हवामहे सनः सविता सुवत्सलिं पुष्टिदां वीरवक्त्रम् उदृत्यं चित्रम् अलिकर्णपुरुषयतुभीमूषुमादरम् इदं विष्णुप्रदद्विष्णुः अग्निर्मूर्धा भुवः अनुमोद्यानुमतिरन्वितनुमते त्वम् अव्यवादं सुष्टुम् अग्नये स्वाहा कृत्तिकाभ्यः स्वाहा अम्बायै स्वाहा दुरायै स्वाहा निदत्ते स्वाहा प्रयन्ते स्वाहा मेघयन्ते स्वाहा वर्षयन्ते स्वाहा चुपनीकायै स्वाहा प्रजापतये स्वाहा रोहिण्यै स्वाहा रोचमानायै स्वाहा प्रजाभ्यः स्वाहा सोमाय स्वाहा मृगशीर्षाय स्वाहा इन्द्रकाभ्यः स्वाहोषधीभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहा रुद्राय स्वाहा रुद्रायै स्वाहा
पिन्वमानायै स्वाहा पशुभ्यः स्वाहा अदित्यै स्वाहा पुनर्वसुभ्यां स्वाहा भूत्यै स्वाहा प्रजात्यै स्वाहा बृहस्पतये स्वाहा शिष्याय स्वाहा ब्रह्मवर्चसाय स्वाहा सर्वेभ्यः स्वाहा श्रेष्ठाभ्यः स्वाहा नन्दशूकेभ्यः स्वाहा पितृभ्यः स्वाहा मघाभ्यः स्वाहा नगाभ्यः स्वाहा गदाभ्यः स्वाहा रुन्दलीभ्यः स्वाहा अर्यम्ने स्वाहा पल्गुनीभ्यः स्वाहा पशुभ्यः स्वाहा भगाय स्वाहा पल्गुनीभ्यः स्वाहा श्रेष्ठाय स्वाहा सवित्रे स्वाहा हस्ताय स्वाहा ददते स्वाहा प्रणते स्वाहा प्रेक्षते स्वाहा प्रतिगृह्णते स्वाहा त्वष्ट्रे स्वाहा चित्राय स्वाहा चैत्राय स्वाहा प्रजायै स्वाहा वायवे स्वाहा निष्ठायै स्वाहा कामचाराय स्वाहा विजित्यै स्वाहा इंद्राग्निभ्याः स्वाहा विशाखाभ्याः स्वाहा श्रेष्ठाय स्वाहा विजित्यै स्वाहा पौर्णमास्यै स्वाहा कामाय स्वाहा गत्यै स्वाहा मित्राय स्वाहा अनुरागेभ्यः स्वाहा मित्रधेयाय स्वाहा विजित्यै स्वाहा इंद्राय स्वाहा ज्येष्ठाय स्वाहा ज्येष्ठाय स्वाहा विजित्यै स्वाहा प्रजापतये स्वाहा मूलाय स्वाहा प्रजायै स्वाहा अभ्य स्वाहा षाढाभ्य स्वाहा समुद्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा षाढाभ्य स्वाहा अनवरय्याय स्वाहा जित्यै स्वाहा ब्रह्मणे स्वाहा विजिते स्वाहा ब्रह्मलोकाय स्वाहा विजित्यै स्वाहा विष्णवे स्वाहा श्रोणाय स्वाहा श्लोकाय स्वाहा सुधाय स्वाहा वसुभ्यः स्वाहा सविष्टाभ्यः स्वाहा अग्राय स्वाहा परीत्यै स्वाहा वरुणाय स्वाहा शतविषये स्वाहा वेषजेभ्यः स्वाहा अजायै कवये स्वाहा प्रोष्ठपदेभ्यः स्वाहा तेजसे स्वाहा ब्रह्मवर्चसाय स्वाहा आहे बुद्धियाय स्वाहा प्रोष्ठपदेभ्यः स्वाहा प्रतिष्ठायै स्वाहा ऊष्णे स्वाहा रेवत्यै स्वाहा पशुभ्यः स्वाहा अश्विभ्याः स्वाहा श्वयुभ्याः स्वाहा श्रोत्राय स्वाहा श्रुत्यै स्वाहा यमाय स्वाहा मवर्णीभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहा अमावास्यायै स्वाहा कामाय स्वाहा गत्यै स्वाहा चन्द्रमसे स्वाहा प्रदीदृश्यायै स्वाहा अहोरात्रेभ्यः स्वाहा तमासेभ्यः स्वाहा मासेभ्यः स्वाहा ऋभ्यः स्वाहा संवत्सराय स्वाहा अन्ने स्वाहा रात्रियै स्वाहा अधिमुक्त्यै स्वाहा उषसे स्वाहा व्युष्टै स्वाहा यूषुष्यै स्वाहा व्युषन्त्यै स्वाहा व्युष्टायै स्वाहा नक्षत्राय स्वाहोदेशदे स्वाहा उद्यते स्वाहोदिताय स्वाहा हरसे स्वाहा भरसे स्वाहा राजसे स्वाहा तेजसे स्वाहा तपसे स्वाहा ब्रह्मवर्चसाय स्वाहा सूर्याय स्वाहा नक्षत्रेभ्यः स्वाहा प्रतिष्ठायै स्वाहा आदित्यै स्वाहा प्रतिष्ठायै स्वाहा विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहा तद्विक्राविण्णो अकारिषं विश्वोरश्वस्य वाजिनः सुरभिनो गाकरत्प्रणआयुः शिराजित् आपोहिष्टामयो भुवस्तानभूत्ये ददातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य वाजयते हनः उषदीरिव मातरः तस्मादङ्गमामवो यस्य क्षयाय जिन्वतः आपो जनयताजनः उदुत्तमं वर्णपाशमस्मतर्वाधमं विपद्यमग्रश्वताय अताव्यमादित्यव्रते तवानागसो अधीर्येष्याम
अस्तब्नाद्यां वृषभो अन्तरिक्षममीनतपरिमाणं पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वेत्राणि वरुणस्य व्रतानि यत्किञ्चेदं वरुणदैवेजने विद्रोहं मनुष्याश्चरामसि अचिति यत्तव धर्मायोऽपि ममानस्तस्मादेन सो देवरीशः हिरवासो यद्विर्मुर्नदीवि यद्वारा सत्यमुदयन्न विद्मः सर्वादा विश्वशितिरेव देवादा ते स्याम वरुणप्रियासः अवदेहेयो वरुण नमो विरवयज्ञे विरीमहे हविर्भिः क्षयन्नस्मभ्यमसुरकुलचेतो राजन्येनागुं शिशिक्षरकृतानि तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेयमानो वरुणेन बोधिरुषमुसमानायुप्रमोषीः हिरण्यवर्णाश्रयपावकाया सुजातकश्यपो यास्मिन्द्रः अग्नियागर्भन्तदिरे विरूपास्तानः पश्यग्रस्यो न भवन्तो या साधुं राजा वरुणो याधिमध्ये सत्यानुदेव पश्यञ्जनानाम् मरुषुदक्षुजयो या पावकास्तानः पश्यग्रस्यो न भवन्तो यासां देवादिविगृह्णन्ति पक्षया अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्राश्चानः पश्यग्रस्यो न भवन्तो शिवेन मा चक्षुषा पश्यता पश्चिमया तनुवोपस्कृततत्त्वचं मे सर्वागुम् अग्निगुं प्रप्सुषतो भवेभो मयिवक्षो परमोजो निदत्तः पवमानस्वर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीत्यते अग्ने कृत्वा ऋतुगुम्रणो यत्ते पवित्रमर्षिषि अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् यस्यै पक्वी सर्वो वीतपृष्टाः तया मदन्तः सदमाध्येषु वयग्रस्याम पतयोरहीनां वैश्वानरो रश्मिर्मा पुनातु वादप्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः रुदावती यज्ञिये मा पुनीतां बृहद्भिः सवितस्विभिः परिशिष्टैर्देवमन्मभिः अग्ने गच्छैः पुनाहि मां येन देवा अपुनत येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरत्येति ऋषिभिः संवृतगुं रसम् सर्वं सपूतमश्नाति स्वदिदं मातरिश्वना पावमानीर्यो अद्येति ऋषिभिः संवृतगुं रसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूदकम् पावमानी स्वस्त्ययनीः सुदुगाहि वयस्पतीः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानीर्तिषन्तु नः इमं लोकमतो अमुं कामान् समर्पयन्तु नः देवीर्देवैः समावृताः पावमानी स्वस्तयनीः सुदुगायि कृतश्च्युतः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति समा पुनातु सोमस्वस्त्या वरुणस्य मीच्याः यमो राजा प्रवृणा विपुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवस्वः तच्छय्यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः यो ब्रह्मा ब्रह्मण उच्चार प्राणैश्चरकृतिवासा पिनाकी ईशानो देवः स न आयुर्ददातु तस्मै जुहोमि हविषा कृतेन विभ्राजमानः शरीरस्य मध्यात् रोचमानो कर्मरुचिर्य आगात् समृत्युवाशानप्रदुद्य घोराण्यमायुषेणो कृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भं यमादात् पुरुरूपं जयन्तम् स्वर्गमायुषेव तयामो द्वेन श्रियं लक्ष्मीमौपदाममलिकां गां षष्ठीं जयामिन्द्रसेनेत्युराहुः तां विद्यां ब्रह्मयोनियुं स्वरूपां यायुषे तर्पयामो गृहेण
दाक्षायण्यः सर्वयोन्यः स्वयोन्यः सहस्रशो विश्वरूपाभिरूपाः ससूनवः सपदयः सयूत्या आयुषेणो मृतन्जुषन्ताम् दिव्यागणा बहुरूपाः पुराणा आयुष्यो न प्रपन्नन्तु वीरान् तेभ्यो जुहोमि बहुधाकृतेन मानप्रजागुमिरीशो मोदवीरान् एकः पुरस्ताद्यैनं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगुंसां पराये सनो हविर्धृतमिहायुषे एतु देवा वसून् रुद्राणादित्यान् मरुदोदसाध्यान् भृगून् यक्षान् गन्धर्वागिश्च पितृभिश्च शत्वान् भृगून् सर्वागिश्चान् गिरसोद सर्वान् विदगं मुत्वा स्वायुष्यामहयाम शश्वत् विष्णो त्वन्नो अन्नमशर्म यच्च सरन्य कृते धारामश्रुत उत्सन्तु कृते अक्षितम् ॐ शान्ति शान्ति शान्तिः जातवेदसे सुनामसोमरायी यतो नितः दिवेदः सनः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तां निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वाः ऊश्च पृथ्वी बहुलान भूर्वी भवारोगायतनयाय शनयोः विश्वानि नो दुर्गादवेदिव सिन्धुर्ननावा दुरितादिपर्षि अग्ने अत्रिवन्मनसा विमानो अस्माकं बोध्यविदातनूनाम् प्रदनाजितपुंसमानमुग्रमग्निं भुवेम परमात् सदस्तात् सनः परिषदति दुर्गाणि विश्वाशामद्देवो अधिदुरितात्यग्निः रत्नोषिणमेभ्यो अत्वरेषु सनाश्च होतानव्यश्च सत्सि स्वांशाग्ने तनुं विप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमहिषो निषिक्तन्तरेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि सम्वसानो वैष्णवीं लोकैहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुष्टप्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां लक्ष्मीं जातवेदो महावहन् तां महावजातवेदो लक्ष्मीमनगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां प्रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं वक्पये श्रीर्मा देवी चुषतां तां सोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं कृतां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो वक्पये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्वरां त्वामृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थलवृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उभयिमां देवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुचिवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् विमृतमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गरीषिणीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं मनसकाममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्वेतां यशा कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आवसृजन्तु स्निग्धानि चिक्लेदवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां निष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहन् आर्द्रां यत्करणीं वृष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहन् तां महावजातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् मेधा देवी जुषमाणा नागात् विश्वाची भद्रासु मनस्यमाना त्वया दुष्टान्तमाना दुरुक्तां बृहत्वदेव विदते सुवीराः त्वया दुष्टऋषिर्भवति देवि त्वया ब्रह्मागतश्रीरुतत्वया
त्वया दुष्टश्चित्रम् विन्दते वसुसानो जुषस्वद्रविणो न मेदे मेधां न इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना वादत्तां पुष्करस्रजा अप्सरासुषया मेधा गन्धर्वेषु च जन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरभिर्जुषदा विश्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा बिम्बमाना सामां मेधा सुप्रतीकाजुषन्तां मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो प्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः आभिर्गीर्भिर्यदतो न भूनमाप्याय हरिवो वर्तमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठवाजो अददे स्याम ब्रह्म प्रावादिष्म तन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ।